ॐ श्रीगायत्र्यय नमः ॐ जगन्मात्रे नमः ॐ परब्रह्मस्वरूपिण्यै नमः ॐ परमार्थप्रदायै नमः ॐ जप्यायै नमः ॐ ब्रह्मतेजोविवर्धिन्यै नमः ॐ ब्रह्मास्त्ररूपिण्यै नमः ॐ भव्यायै नमः ॐ त्रिकालध्येयरूपिण्यै नमः ॐ त्रिमूर्तिरूपायै नमः ॐ सर्वज्ञायै नमः ॐ वेदमात्रे नमः ॐ मनोन्मन्यै नमः ॐ बालिकायै नमः ॐ तरुण्यै नमः ॐ वृद्धाय नमः ॐ सूर्यमण्डलवासिन्यै नमः ॐ मन्देहदानवध्वंसकारिण्यै नमः ॐ सर्वकारणायै नमः ॐ हंसारूढायै नमः ॐ वृषारूढायै नमः ॐ गरुडारोहिण्यै नमः ॐ सुभायै नमः ॐ ष्कुक्ष्यय नमः ॐ त्रिपदायै नमः ॐ शुद्धायै नमः ॐ पञ्चशीर्षायै नमः ॐ त्रिलोचनायै नमः ॐ त्रिवेदरूपाय नमः ॐ त्रिविधायै नमः ॐ त्रिवर्गफलदायिन्यै नमः ॐ दशहस्तायै नमः ॐ चन्द्रवर्णायै नमः ॐ विश्वामित्रवरप्रदायै नमः ॐ दशायुधराय नमः ॐ नित्यायै नमः ॐ सन्तुष्टायै नमः ॐ ब्रह्मपूजितायै नमः ॐ आदिशक्त्यै नमः ॐ महाविद्यायै नमः ॐ सुषुम्नाभायै नमः ॐ सरस्वत्यै नमः ॐ चतुर्विंशत्यक्षराध्याय नमः ॐ सावित्र्यय नमः ॐ सत्यवत्सलायै नमः ॐ सन्ध्याय नमः ॐ रात्र्यै नमः ॐ सन्ध्यारात्रिप्रभाताख्याय नमः ॐ साङ्ख्यायनकुलोद्भवाय नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वविद्याय नमः ॐ सर्वमन्त्राद्यै नमः ॐ अव्यायै नमः ॐ शुद्धवस्त्रायै नमः ॐ शुद्धविद्याय नमः ॐ शुक्लमाल्यानुलेपनायै नमः ॐ सुरसिन्धुसमायै नमः ॐ सौम्यायै नमः ॐ ब्रह्मलोकनिवासिन्यै नमः ॐ प्रणवप्रतिपाद्यार्थायै नमः ॐ प्रणतोद्धरणक्षमायै नमः ॐ जलाञ्जलिसुसन्तुष्टायै नमः ॐ जलगर्भायै नमः ॐ जलप्रियायै नमः ॐ स्वाहायै नमः ॐ स्वधायै नमः ॐ सुधासंस्थायै नमः ॐ स्रौषड्वौषड् वषक्रियायै नमः ॐ सुरभ्यै नमः ॐ ॐडसकलायै नमः ॐ मुनिवृन्दनिषेवितायै नमः ॐ यज्ञप्रियायै नमः ॐ यज्ञमूर्त्यै नमः ॐ सृक्सृवाज्यरूपिण्यै नमः ॐ अक्षमालाधरायै नमः ॐ अक्षमालासंस्थायै नमः ॐ अक्षराकृत्यै नमः ॐ मधुश्छन्द नमः ॐ स्वच्छन्दायै नमः ॐ छन्दसान्निध्यै नमः ॐ अङ्गुलीपर्वसंस्थानाय नमः ॐ चतुर्विंशतिमुद्रिकायै नमः ॐ ब्रह्ममूर्त्यै नमः ॐ रुद्रसिखायै नमः ॐ सहस्रपरमायै नमः ॐ अम्बिकायै नमः ॐ विष्णुहृदयायै नमः ॐ अग्निमुख्यै नमः ॐ शतमध्याय नमः ॐ शवराय नमः ॐ सहस्रदळपद्मस्थाय नमः ॐ हंसरूपायै नमः ॐ निरञ्जनायै नमः ॐ चराचरस्थायै नमः ॐ चतुरायै नमः ॐ सूर्यकोटिसमप्रभायै नमः ॐ पञ्चवर्णमुख्यै नमः ॐ धात्रे नमः ॐ चन्द्रकोटिशुचिस्मितायै नमः ॐ महामायाय नमः ॐ विचित्राङ्ग्यै नमः ॐ मायाबीजनिवासिन्यै नमः ॐ सर्वयन्त्रात्मिकाय नमः ॐ सर्वतन्त्रस्वरूपायै नमः ॐ जगद्धितायै नमः ఓం మర్యాదపాలికాయ నమ ఓం మాన్యాయ నమ మహామంత్రఫలప్రద నమ్మ